त्रितलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणं त्रिशकै बिल्वपत्रैच्छा अच्छिद्रैः कोमलै शुभै तव पूजां करिष्यामि एकबिल्वं शिवार्पणं कोटिकन्यामहादानं तिलपर्वतकोटयः काञ्चनं शैलदानेन एकबिल्वं शिवार्पणं काशीक्षेत्रनिवासं च कालभैरवदर्शनं प्रयागे माधवं दृष्ट्या एकबिल्वं शिवार्पणम् इन्दुवारे व्रतं स्थित्वा निराहारो महेश्वर नक्तं हौष्यामि देवेश एकबिल्वं शिवार्पणं रामलिङ्गप्रतिष्ठा वैवाहिककृतं तदा तटाका नीचसन्धानम् एकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रं च आयुधं शिवपूजनं कृतं नाम सहस्रेण एकबिल्वं शिवार्पणम् उमया सह देवेश नन्दिवाहनमेव च भस्मलेपनसर्वाङ्गम् एकबिल्वं शिवार्पणं सालग्रामेषु विप्राणं तटकां दूषकूपयोज्ञकोटिसहस्रस्यै एकबिल्वं शिवार्पणम् दन्तिकोटिसहस्रेषु अश्वमेशतक्रतौ च कोटिकन्यामहाधानम् एकबिल्वं शिवार्पणं बिल्वानां दर्शनं पुण्यं स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणं सहस्रवेदपाठेषु ब्रह्मस्थपावनमुच्यते अनेकव्रतकोटीनाम् एकबिल्वं शिवार्पणम् अन्नदानासहस्रेषु सहस्रोपनयनं तदा अनेकजन्मपानि एकबिल्वं शिवार्पणं बिल्वाष्टकमिदं पुण्यं यः शिवसन्निधौ शिवलोकामवाप्नोति केकबिल्वं शिवार्पणम्